अथ श्रीमद्भागवतमहापुराणं स्कन्दं 5 अध्यायं 7 अथ पञ्चमस्कन्धः सप्तमोऽध्यायः। श्रीशुक उवाच भरतस्तु महाभागवतो यदा भगवत अवनितलपरिपालनाय सञ्चिन्तितः तद् अनुशासनपरः पञ्चजनीं विश्वरूपदुहितरम् उपयेमे। तस्यामु ह व आत्मजान् कार्त्स्न्येन अनुरूपान् आत्मनः पञ्चजनयामास भूतादिरिव भूतसूक्ष्माणि। सुमतिं राष्ट्रभृतं सुदर्शनम् आवरणं धूम्रकेतुम् इति अजनाभं नामैतद्वर्षं भारतमिति यत आरभ्य व्यपदिशन्ति। स बहु विन्महीपतिः पितृपितामहवत् उर्वत्सलतया स्वे स्वे कर्मणि वर्तमानाः प्रजाः स्वधर्मम् अनुवर्तमानः पर्यपालयत्। ईजे च भगवन्तं यज्ञक्रतुरूपं क्रतुभिः उच्छावचैः श्रद्धया आहृत अग्निहोत्र दर्शपूर्णमास चातुर्मास्य पशु सोमानां प्रकृतिविकृतिभिः अनुसवनं चातुर्होत्रविधिना। सम्प्रचरत्सु नानायागेषु विरचिताङ्गक्रियेषु अपूर्वं यत्तत् क्रियाफलं धर्माख्यं परे ब्रह्मणि यज्ञपुरुषे सर्वदेवतालिङ्गानां मन्त्राणाम् अर्थनियमाकतया साक्षात् कर्तरि परदेवतायां भगवति वासुदेव एव भावयमान आत्मनैपुण्यमृदितकषायो हविषु अध्वर्युभिः गृह्यमाणेषु स यजमानो यज्ञभाजो देवांस्तान् पुरुषावयवेषु अभ्यध्यायत्। एवं कर्मविशुद्ध्या विशुद्धसत्त्वस्यान्तर्हृदय आकाशशरीरे ब्रह्मणि भगवति वासुदेवे महापुरुषरूप उपलक्षणे श्रीवत्सकौस्तुभवनमाला अरिदरगदादिभिः उपलक्षिते निजपुरुषहृल्लिखितेनात्मनि पुरुषरूपेण विरोचमान उच्चैस्तरां भक्तिः अनुदिनं एधमानरया अजायत। एवं वर्षायुत सहस्रपर्यन्त अवसितकर्मनिर्वाण अवसरो अधिभुज्यमानं स्वतनयेभ्यो रिक्तं पितृपैतामहं यथादायं विभज्य स्वयं सकलसम्पन्निकेतात् स्वनिकेतात् पुलहाश्रमं प्रवव्राज। यत्र ह वाव भगवान् हरिरद्यापि तत्रत्यानां निजजनानां वात्सल्येन सन्निधाप्यत इच्छारूपेण। यत्राश्रमपदानि उभयतो नाभिभिः दृशच्चक्रैः चक्रनदीनाम सरित्प्रवरा सर्वतः पवित्रीकरोति। तस्मिन् वाव किल स एकलः पुलहाश्रम उपवने विविधकुसुमकिसलयतुलसिकाम्बुभिः कन्दमूलफलोपहारैश्च समीहमानो भगवत आराधनं विविक्त उपरतविषयाभिलाषः उपभृत उपशमः परां निवृत्तिम् अवाप। तयेत्थम् अविरतपुरुषपरिचर्यया भगवति प्रवर्धमान अनुरागभरद्रुतहृदयशैथिल्यः प्रहर्षवेगेनात्मनि
उद्भिद्यमान रोमपुलककुलक औत्कण्ठ्य प्रवृत्तप्रणयबाष्प निरुद्धावलोकनयन एवं निजरमणारुणचरणारविन्द अनुध्यानपरिचितभक्तियोगेन परिप्लुतपरमाह्लादगम्भीरहृदय ह्रदावगाढधिषणस्तामपि क्रियमाणां भगवत्सपर्यां न सस्मार। इत्थं धृतभगवद्व्रत ऐणेयाजिनवाससा अनुसवन अभिषेकार्द्र कपिशकुटिलजटाकलापेन च विरोचमानः सूर्यर्चा भगवन्तं हिरण्मयं पुरुषमुज्जीहाने सूर्यमण्डले अभ्युपतिष्ठन् एतत् उहोवाच। परो रजः सवितुर्जातवेदो देवस्य भर्गो मनसेदं जजान सुरेतसादः पुनराविश्य चष्टे हंसं गृध्राणं नृषदृङ्गिरामिमः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे भरतचरितभगवत्परिचर्यायां सप्तमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।